हरिः ओं सर्वेभ्यो नमस्कारः। अत्र पश्यन्तु कृष्णं बलरामं च सुभद्रं वयं हेल्सिङ्कियां जगन्नाथरथयात्रां पश्यामः। देवाः सर्वैः सह मिलितुं वीथिषु आगच्छन्ति। भक्ताः आनन्देन नृत्यन्ति, सर्वे हरे कृष्णं महामन्त्रं गायन्ति। सर्वे एतावन्तः प्रसन्नः आसन्। जगन्नाथरथयात्रां दृष्ट्वा अहं बहु प्रसन्नः अभवम्। पुष्पाणि अपि प्रसन्नानि इव दृश्यन्ते। पुष्पाणि रङ्गोली इव निर्मिताः सन्ति। सम्पूर्णं वातावरणं जगन्नाथरथयात्रायाः प्रतीक्षं कुर्वन् इव दृश्यते। भगवान् जगन्नाथः सर्वं रक्षतु। पुनर्मिलामः। जय जगन्नाथ।